श्रीगुरुभ्यो नमः श्रीमहागणाधिपतये नमः हरिः ॐ ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनामुपविष्टवस्तवम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतां शृण्वन्नोदिभिस्तेदसादनम् श्रीगुरुभ्यो नमः श्रीमहागणाधिपतये नमः हरिः ॐ ॐ प्रजापतिर्देवान् सृजतां ते पाप्मना सन्दिता अजायन्त तान् वियज्जियत् यद्वियज्जियत् तस्माद्विद्युत् तमवृष्टतु यदवृष्टतु तस्माद्वृष्टिः तस्माद्यत्र एते देवते अभिप्रापृतः विचैवस्य तत्र पाप्मानन्दितः वृष्टतश्च सैषा मे वाकोसाग्निहोत्र एव सम्पन्नः अथो आहुः सर्वेषु यज्ञचतुष्पिः होष्यन्नपोपस्पृशेत् विद्युदसि विद्यमे पाप्मानमिति अथ हृत्वोपस्पृशेत् वृष्टिरसि वृष्टिमे पाप्मानमिति यक्ष्यमाणो वेष्ट्वा वा विजहैवास्यैते देवते पाप्मानञ्जतः वृष्टतश्च अप्यभुंहो हारुणिः ब्रह्मचारिणे प्रश्नान्द्रोच्च प्रजिहाय फलेः प्रक्षन्दय्यां पातुं वृक्षम् वेत्थसाभ्यत्रान् अवेत्था इति त्वमागत्यवपृच्छ आचार्यो मा प्राहयसीतुं वेत्थसाभ्यत्रान् अवेत्था इति सहोवाच वेदेति सकस्मिन् प्रतिष्ठित इति फलोरजसीति कस्तद्यत् फलोरजा इति एष वामस फलोरजा इति होवाच य एष तपति एषोर्वाग्रजा इति तकस्मिन् वेषयति सत्य इति किन्तत् सत्यमिति तप इति कस्मिन्नु तप इति बल इति किन्तत् बलमिति प्राण इति मा स्म प्राणमधिपृच्छ इति माचार्यो अब्रवीदिति होवाच ब्रह्मचारीयम् सहोवाच प्रक्षोदयां पापिः यद्वै ब्रह्मचारिन् प्राणमत्य पृच्छ्यः मूर्धा ते व्यपतिष्यतु अहं तु आचार्याच्छ्रेयान् भविष्यामि यो मा वादु यो मा सावित्रे संवादिष्ठेति तस्मात् साभित्रेण संवदे तङ्घम् श्रियो वै सावित्रमिजुषा सावित्रे संवदते सः अस्मिन् क्षियम् दधाति अन्वहवा अस्मासौ तमन् क्षियम् मन्यते अन्वस्मै श्रीस्तपो मन्यते अन्वस्मै तपो बलम् मन्यते अन्वस्मै बलम् प्राणम् मन्यते स यदाः संज्ञानम् विज्ञानम् दर्श दृष्टेति एष एव तद् अथ यदाः प्रस्तुतम् विष्णुधर्मम् श्रुत्वा संवदीति एष एव तद् एष ह्येव तान्यहानि एष रात्रयः अथ यदाः क्षत्रकेतुर्दाता प्रदाता सविता प्रसविताभिशास्थानुबद्धेति एष एव तद् एष ह्येव तेन्धो मुहूर्ताः एष रात्रेः